साहित्य द्वारा यजमानस्य गृहे सकलविध प्रतिबंधक निवृत्ति द्वारा सकल शुभ परंपरा वाप्तिरस्तु मनोभीष्ट सिद्धिरस्तु श्री भूनिवास समेत श्रीनिवास देवता परिपूर्ण कृपा कटाक्ष फल सिद्धिरस्तु अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु सत्या एता आश्रस्तन्तु समस्त सन्मंगलानि सन्तु सत्यास्तन्तु यजमानस्य कामां यज्ञेन यज्ञमेजन्त देवास्तान् धर्माणि प्रथमान्यासन्न ते हनागं महिमानस्सन्ते पूर्वे साध्यास्सन्ति देवाः आवाहित देवान् यथास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च हरिः ओम् सर्वे जनाः सुजना भवन्तु सुजना सुखिनो भवन्तु अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु हरिः ओम् स्वस्ति।